पाठ षष्ठदश विनोद कणिकाः किम शब्दः चित अव्यय वृष्टि कारणात् अध्यापकः सर्वान् छात्रान् अवदत् क्रिकेट क्रीडायाः मम प्रत्यक्षम् अनुभवः अस्मिन् विषये निबंधम् लिखत् सर्वे छात्राः लेखने व्यस्ताः अभवन् एकः छात्रः न किञ्चिद् लिखति अध्यापकः किं त्वं न लिखसि छात्रः मया लिखितम् अध्यापकः किं तत् दर्शय छात्रः संचिकां ददाति तत्र लिखितम् क्रिकेट क्रीडा तु वृष्टिकारणात् स्थगिता ज्योतिषिकस्य उपदेशः एकः पुरुषः ज्योतिषिकस्य समीपम् आगत्य मम हस्ते कण्डूतिः भवति ज्योतिषिकः तदा धनम् आगमिष्यति पुरुषः मम कर्णे अपि कण्डूतिः ज्योतिषिकः कर्णाभरणम् अपि प्रापस्यसि पुरुषः मम कण्ठे अपि ज्योतिषिकः कोपेन धावित्वा वैद्यं प्रति गच्छ त्वं चर्मरोगेण ग्रस्तः श्वः करणीयं कार्यम् अदैव्य कश्चिद् विद्यार्थी शनिवासरे शय्यायां शयित्वा कथापुस्तकं पठति स्म पिता कौतूहलेन अपृच्छत् किं भोः अद्य विद्यालयं न आगच्छः किम् अद्य अवकाशः पुत्र न न अवकाशः तु श्वः रविवासरे परं मया अधुना एव पठितं यत् श्वः करणीयानि कार्याणि अद्यैव करोति बुद्धिमान् भीतः मास्तु दीपकः आगच्छतु अन्तः कुक्कुरात् भीतः मा अस्तु भवान् संचितः किं सः न दशति दीपकः दशति न वा निश्चयेन न जानामि एषः कुक्कुरः ह्यः एव क्रीतः शुल्कं प्रवेशाय उद्यानस्य प्रवेशद्वारे फलके लिखितम् आसीत् उद्याने विहारः निःशुल्कः एतत् पठित्वा सन्तुष्टः कश्चित् कृपणः अन्तः गन्तुम् तत्परोऽभवत् उद्यान रक्षकः तं निवारयति कथयति च दश रूप्यकाणि दातव्यानि प्रवेशार्थं कृपणः निःशुल्कः विहारः इति लिखितं फलके उद्यान रक्षकः विहारः नूनमेव निःशुल्कः परं प्रवेशः तु सशुल्कः विशेष किम शब्द के रूपों में चित प्रत्यय लगाने पर अनिश्चय वाचक सर्वनाम बन जाते हैं जैसे कह कौन कह जमा चित कश्चित कोई कौ कौन दो कौ जमा चित कौ चित कोई दो के कौन सब के जमा चित के चित कोई सब कम किसको कम जमा चित कंचित किसी को कस्मिन किसमें कस्मिन जमा चित कस्मिंश्चित किसी में इस प्रकार अनिश्चय वाचक सर्वनाम शब्द रूप बनते हैं